रुचिरा द्वितीयो भागः सप्तम वर्गाय संस्कृत पाठ्यपुस्तकम् प्रवाचकः पाठकोपनाम राजीवनयनः दशमः पाठः विश्वबंधुत्वम् उत्सवे व्यसने दुर्भिक्षे राष्ट्रविप्लवे दैनंदिन व्यवहारे च यः सहायतां करोति सः बन्धुः भवति यदि विश्वे सर्वत्र एतादृशः भावः भवेत् तदा विश्वबन्धुत्वं सम्भवति परन्तु अधुना निखिले संसारे कलहस्य अशान्तेः च वातावरणम् अस्ति मानवाः परस्परं न विश्वसन्ति ते परस्य कष्टं स्वकीयं कष्टं न गणयन्ति अपि च समर्थाः देशाः असमर्थान् देशान् प्रति उपेक्षाभावं प्रदर्शयन्ति तेषाम् उपरि स्वकीयं प्रभुत्वं स्थापयन्ति संसारे सर्वत्र विद्वेषस्य शत्रुतायाः हिंसायाः च भावना दृश्यते देशानां विकासः अपि अवरुद्धः भवति इयं महती आवश्यकता वर्तते यत् एकः देशः अपरेन देशेन सह निर्मलेन हृदयेन बन्धुतायाः व्यवहारं कुर्यात् विश्वस्य जनेषु इयं भावना आवश्यकी ततः विकसितयोः देशयोः मध्ये स्वस्था स्पर्धा भविष्यति सर्वे देशाः ज्ञानविज्ञानयोः क्षेत्रे मैत्रीभावनया सहयोगेन च समृद्धिं प्राप्तुं समर्थाः भविष्यन्ति सूर्यस्य चन्द्रस्य च प्रकाशः सर्वत्र समानरूपेण प्रसरति प्रकृतिः अपि सर्वेषु समत्वेन व्यवहरति तस्मात् अस्माभिः सर्वैः परस्परं वैरभावम् अपहाय विश्वबन्धुत्वं स्थापनीयम् अतः विश्वस्य कल्याणाय एतादृशी भावना भवेत् अयं निजः परो वेति गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम् शब्दार्थः व्यसने व्यक्तिगत संकट पर दुर्भिक्षे अकाल पड़ने पर राष्ट्र विप्लवे राष्ट्र या देश पर आपदा आने पर विश्व बंधुत्वम विश्व के प्रति भाईचारा विश्वसंति विश्वास करते हैं स्वकीयम अपना उपेक्षा भावम अनादर की भावना विद्वेषस्य शत्रुता का अवरुद्धः बाधित स्पर्धा होड़ मुकाबला ध्यातव्यम ध्यान देना चाहिए ज्ञायते जाना जाता है समत्वेन समान भाव से अपहाय छोड़कर परोवेति अथवा पराया लघुचेतसाम शुद्र हृदय वालों का वसुधैव धरती ही कुटुंबकम परिवार अभ्यासः उच्चारणं कुरुत दुर्भिक्षे राष्ट्रविप्लवे विश्वबन्धुत्वं विश्वसन्ति उपेक्षाभावं विद्वेषस्य ध्यातव्यं दुःखभाग् प्रदर्शयन्ति